संतानं चिन्तयेत्कण्ठं भास्वत्कौस्तुभभासकं वैकुण्ठस्याखिला वेदाः कीर्यन्ते अनिशं यतः यस्मात् प्रदेशात् निखिलाः वेदाः उच्चार्यन्ते तादृशम् अङ्गम् अवयवं कान्तिमत् भवताप अपनोदीड्यं श्रीपतेः मुखपङ्कजम्। तत्रैव स्पष्टतया उक्तं वर्तते श्रीपतेः मुखपङ्कजम्। श्रीपतिः लक्ष्म्याः पतिः भगवान् नारायणः यः अस्ति तस्य मुखपङ्कजम् जानन्त्येव भवन्तः पङ्कजं नाम कमलम् इति। पङ्के जायते इति पङ्कजम्। तथा च मुखं येन प्रकारेण वर्तते इति चेत् कमलवत् वर्तते, कमलसदृशेन वर्तते। यथा कमलम् अत्यन्तं रमणीयं भवति तथैव भगवतः मुखमपि द्रष्टुं रमणीयं भवति। सर्वेपि कमलपुष्पं दृष्ट्वैव सन्तोषम् अनुभवन्ति। एवं किल कमलपुष्पं दृष्ट्वैव केवलं दर्शनमात्रेण ते आनन्दं सन्तोषम् अनुभवन्ति, आह्लादम् अनुभवन्ति। तावत् रमणीयं यथा कमलपुष्पं भवति तद्वत् भगवतः मुखमपि तादृशं रमणीयम् अस्ति इति कृत्वा पङ्कजेन सादृश्यम् अत्र आचार्याः ददति। अपि च तादृशमुखस्य कान्तिः शोभा कथम् अस्ति इति चेत् यामिनीनाथ सहस्रामित कान्तिमत् इति एकं विशेषणं दत्तम् अत्र। यामिनीनाथ सहस्रामित कान्तिमत् एकमेव शब्दं। यामिनी इति शब्दस्य कः अर्थः? यामिनी इति शब्दस्य रात्रं रात्रिः इति अर्थः। यामिनी अर्थः कः? रात्रिः। तथा च यामिन्याः नाथः, यामिनी नाथः अर्थात रात्रेः नाथः। यथा सूर्यः दिवानाथः, एवमेव चन्द्रः रात्रेः नाथः अर्थात अधिपतिः। यदि चन्द्रः नागच्छति चेत् तर्हि रात्रिः भवितुम् अर्हति वा? नार्हति। रात्रिः न आगच्छत्येव। चन्द्रोदयेनैव रात्रिः सम्भवति। तथा च चन्द्रः रात्रिकालस्य अधिपः। तथा च यामिनीनाथः नाम चन्द्रः इति अवगन्तव्यम्। तस्मादपि यथा वयं पश्यामः चन्द्रस्य कान्तिः कीदृशी अस्ति सर्वेपि जानन्ति एव। चन्द्रस्य कान्तिः, चन्द्रस्य शोभा कथं भवति इति। पौर्णिमास्यां सर्वेपि यदि गृहात् बहिरागच्छन्ति चेत् यदा चन्द्रं पश्यामः तर्हि कियान् आह्लादकरः भवति। तथैव चन्द्रादपि सहस्रं, चन्द्रादपि सहस्रम् इति एकम् अर्थं कर्तुं शक्यते। अथवा चन्द्राणां सहस्रं। चन्द्राणाम् इति यदि षष्ठी तत्पुरुषसमासं कुर्मः तदा किं भवति इति चेत् चन्द्र इंटू सहस्रं भवति। इंटू अर्थात् तत्र मल्टिप्लिकेशन् भवति। सहस्रचन्द्राः यदि एकस्मिन्नेव प्रदेशे आगच्छन्ति चेत् तदा तेषां सहस्राणां चन्द्राणां कान्तिः यथा स्यात् ततोपि अमितकान्तिमत्
ततोपि अमितकान्तिमत् नाम अधिककान्तिमान् अथवा अधिककान्तिमत् भवति भगवतः नारायणस्य मुखम्। सुन्दरम्। सुन्दरम्। भगवतः मुखस्य कान्तिः शोभा कीदृशी अस्ति इति अत्र वर्णनम् आचार्यमध्वैः कृतम् अस्ति। यथा सहस्रचन्द्राः अथवा सहस्रचन्द्राणां कान्तिः यथा स्यात् ततोपि अतिशयेन ततोपि आधिक्येन कान्तिमान् कान्तिमद् भवति भगवतः मुखकमलम् इति अस्य पदस्य अर्थः। अपि च भवताप अपनोदीड्यम्। भवः नाम कः? संसारः। यथा वयं भगवतः भवपरिहारक इति अनेन नाम्ना वयं स्तोत्रं कुर्मः। भवपरिहारक, भवनाशक इति। भवशब्दस्य अर्थः कः इति चेत् संसारः इति अर्थः। तादृश भवस्य संसारस्य तापः नाम कः? दुःखादयः। दुःखं, क्लेशः, कष्टः, व्याधिः इति नैके प्रभृतयः। तापशब्देन यदि तापत्रयं स्वीकुर्मः, तापत्रयं नाम आध्यात्मिक, आधिभौतिक, आदिदैविक। आध्यात्मिक नाम किम्? आत्मनः जायते यत् तापः अस्ति सः आध्यात्मिकः भवति। आदिभौतिकः इति चेत् प्रपञ्चे भूतपदार्थाः ये सन्ति, जलं, पर्वतः इत्यादि पञ्चभूतपदार्थाः, भौतिकपदार्थाः ये सन्ति, तेभ्यः तादृशपदार्थेभ्यः यत् कष्टम् आगच्छति अथवा यत् दुःखम् आगच्छति तद्दुःखादयः आदिभौतिक दुःखम् इति शब्देन व्यवह्रियते। अर्थात् एर्थक्वेक, वोल्केनो अथवा सुनामी इत्यादयः जानन्ति वा? एतत् सर्वमपि आदिभौतिकशब्देन व्यवह्रियते। आदिदैविक नाम किम्? दैवात् अर्थात् अदृष्टवशाद् वा अथवा प्रारब्धकर्मवशाद् वा अथवा देवानां शापबलेन वा ये दुःखादयः समागच्छन्ति ते सर्वे आदिदैविक तापः इति शब्देन व्यवह्रियते। इत्येवं रीत्या तापत्रयाणि सन्ति: आध्यात्मिक, आदिभौतिक, आदिदैविक। तापशब्देन एतत् सर्वमपि वयं अस्माभिः स्वीकर्तव्यम्। तथा च संसारे अनुभूयमानाः ये तापाः सन्ति, संतापः, दुःखादयः ये सन्ति, तादृशानां तापानाम् अपनोदि नाम किम्? परिहारकम्, संहारकम्, नाशकम् इति अर्थः। तथा च मुखं, भगवतः मुखं न केवलं भवस्य तापपरिहारे समर्थः किन्तु श्रेष्ठः। ईड्यं नाम श्रेष्ठः इति अर्थः। आढ्यः, ईड्यः एतत् सर्वमपि श्रेष्ठः इत्यस्मिन् अर्थे प्रयुज्यते। धनाढ्यः इति वदामः खलु। धनाढ्यः नाम किम्? धनयुतः, युतः यस्य सकाशे अधिकं धनं भवति सः धनाढ्यः। अधिकं धनम् अर्थात् श्रेष्ठः, धनेन आढ्यः इति अर्थः।
परन्तु तद्वद ईड्य इच् अपि पूज्य कदाचित् अर्थे स्वीक्रियते। आम् आम् सत्यं समर्थः अधिपः इत्यस्मिन् अर्थे ईड्यः आद्यशब्दादयः प्रयुज्यते। तथा च भगवतः मुखकमलं संसारतापत्रयनिवारणे समर्थः समर्थम् अथवा श्रेष्ठम् इति वक्तुकामाः आचार्यमध्वाः एतत् शब्दं प्रयुञ्जते। भवताप अपनोदीड्यम् अत्र पदचतुष्टयं वर्तते। भवताप अपनोदि ईड्यम् इति। भवस्य तापः भवतापः, भवतापस्य अपनोदि भवतापापनोदि, भवतापापनोदिषु ईड्यम् भवताप अपनोदीड्यम् इति अत्र समासः करणीयः। महोदय न स्पष्टम् अवगच्छामि, अपनोदि किमर्थं तत्र एतादृशः नोदि ओ अपनोदि अत्र अन्ते इकारः वर्तते, तत्परे ईड्यम् ईकारः वर्तते। द्वयोः मिलित्वा यदा सन्धिः भवति तदा इ प्लस् इ इस् इक्वल् टु सवर्णदीर्घसन्धिः अपनोदीड्यम् इति भवति। अपनोदि इत्युक्ते प्रतिपादिकं तत्र अपनोदिन् अपनोदिन् शब्द अपनोदिन् नकारान्त शब्द नकारान्त अस्तु अस्तु इदानीं ज्ञातम्। अवगतं वा? स्मरेत अर्थः स्मर्तव्यम् इति अर्थः। अत्र आशीर्लिङ्ग धातुयुक्तः धातुरूपं। तथा च स्मरेत इति शब्दस्य स्मर्तव्यम् इति विध्यर्थे अत्र प्रयुक्तम्। यामिनीनाथ सहस्रामित कान्तिमत् भवतापापनोदीड्यं श्रीपतेः मुखपङ्कजं स्मरेत इति अत्र अन्वयः। सुन्दरम्, उत्तमम् उत्तमम्। अन्ना महोदय उपमा अवगतं वा? अद्भुता। महोदय अवगता? पद्मवती महोदय आम्। अन्ना महोदय तत्त्वजिज्ञासु इति वर्तते अत्र नाम। आं महोदय, धन्यवादः। तदनन्तरम् एतावत् पर्यन्तं भगवतः अवयववर्णनम् आचार्यमध्वैः कृतम्। एतावत् पर्यन्तम् अर्थात् अष्टमश्लोकपर्यन्तं द्वितीयश्लोकादारभ्य अष्टमश्लोकपर्यन्तं मुखवर्णनं, पादादारभ्य मुखवर्णनं, मुखपर्यन्तं प्रत्येकस्य अवयवस्य वर्णनम् आचार्यमध्वैः कृतम्। सम्प्रति तादृशेऽस्मिन् मुखे मुखकमले यः मन्दहासः अस्ति तस्य वर्णनम् अधुना आचार्यमध्वैः क्रियते। अर्थात् आचार्यमध्वानां मूलभूतः अयं विषयः प्रतिपादितः अस्ति। न केवलं भगवतः सम्पूर्णस्य शरीरस्य सामर्थ्यादिकम् अस्ति, किन्तु भगवतः प्रत्येकस्य अवयवस्य अथवा अवयवात् यः विकारादयः समुत्पद्यन्ते तेषाम् अपि तादृशी शक्तिः अस्ति इति आचार्यमध्वानां मूलभूतः प्रतिपादितः विषयः अस्ति। अर्थात् यत्र कुत्रापि भगवतः सम्पूर्णे शरीरे वा अथवा भगवतः अवयवेषु वा
अथवा भगवतः अवतारभूतेषु रूपेषु वा अथवा भगवतः विकारेषु वा यत्र कुत्रापि भेदः नास्ति। सर्वत्र भगवान् संपूर्णः, सर्वत्र भगवान् संपूर्णतया सन्निहितः। यत्र कुत्रापि भगवतः भगवद्रूपेषु वा भगवदङ्गेषु वा भगवद्विकारेषु वा यत्र कुत्रापि भेदः अस्माभिः न चिन्तनीयः इत्येव आचार्यमध्वाः स्वेषां भुजम् उद्धृत्य प्रतिपादयन्ति। यतोहि दृष्टान्तं पश्यामः। भगवतः अवतारेषु रामकृष्ण इत्यादि रूपाणि अपि सन्ति। भगवति नारायणे यादृशी शक्तिः अस्ति तादृशी एव शक्तिः भगवतः अवतारभूते श्रीकृष्णे अपि अस्ति, श्रीरामे अपि अस्ति, वामन परशुराम नरसिंह इत्यादि रूपेषु अपि तादृशी एव शक्तिः अस्ति इति सर्वैरपि अवगन्तव्यम्। यतोहि केचन एवमपि प्रश्नं कुर्वन्ति, वैष्णवाः उच्यन्ते खलु भगवतः रागादयः इच्छादयः न सन्ति इति वयं वदामः खलु। भगवतः सः नित्यतृप्तः, तस्य रागादयः किमपि नास्ति इति वयं वदामः। तर्हि नास्तिकाः एवं पृच्छन्ति, कृष्णावतारे सः भोगासक्तः भूत्वा यावन्तः स्त्रीः सह विवाहं परिणयं कृतवन्तः, 16 स्त्री सहस्रेश इति स्तोत्रे एव वदामः। 16 सहस्र स्त्रियः सह परिणयं कृतवन्तः। तर्हि एतादृशः भोगासक्तः न कोऽपि जगति नास्ति इति नास्तिकाः आक्षेपं कुर्वन्ति। अर्थात् वयम् अत्र उत्तरं ददामः, भगवान् सः नित्यतृप्तः। यथा मूलरूपे सः नित्यतृप्तः, अत्रापि अवतारभूते अवतारकाले अपि सः नित्यतृप्तः एव। तस्य स्त्रीभिः न कमपि सुखं सः प्राप्नोति। अर्थात् स्त्रीणाम् अनुग्रहार्थं यदि भागवतं वयं शृण्मः, तत्र स्पष्टतया उक्तं 16 सहस्र स्त्रियः तस्मिन् काले यदि बहिरागत्य जीवनं कुर्वन्ति स्वातन्त्र्येण, तर्हि यावन्तः पुरुषाः आगत्य अथवा चक्रवर्तिनः अथवा बलशालिनः आगत्य तेषां मानादिकम् अपहरणं कुर्यात्, समाजस्य कियान् क्लेशः स्यात्, स्त्रीणां कियान् क्लेशः स्यात् इति विचिन्त्यैव सः तेषां परिणयं कृतवान्। अपि च परिणयमपि स्वेच्छाधीनः भूत्वा न कृतवान्। यदा ताः स्त्रियः एव यदा प्रार्थितवन्त्यः, तदैव श्रीकृष्णः ताः स्त्रियः विवाहं कृतवन्तः। तावत्पर्यन्तं सः एव एकाकी भूत्वा अथवा सः एव निश्चयं कृत्वा ताः स्त्रियः न विवाहं कृतवन्तः। तासां प्रार्थनानुसारेणैव परिणयं कृतवन्तः। एतत् सर्वैरपि अवगन्तव्यम् इति भागवतग्रन्थः अस्मान् उपदेशं करोति। तर्हि यदा इतरेषाम् आनुकूल्याय यदि कुर्मः, तर्हि तद् अस्माकं
भोगाय भवति वा? न भवति। यथा अस्माकं माता अस्माकं कृते पाकादीन् सज्जीकृत्य अन्नादिकं ददाति। तत्र पाककरणे कियान् क्लेशः भवति। मातुः भोगाय भवति वा? न भवति। तद्वत् अत्रापि श्रीकृष्णस्य भोगाय श्रीकृष्णः ताः स्त्रियः विवाहं न कृतवान्, किन्तु स्त्रीणाम् अनुग्रहार्थम् एव कृतवान्। तत्तु स्त्रीणां प्रार्थनानुसारेणैव कृतवान् इति अयं विचारः अस्माभिः विज्ञेयः। अवगतं वा? आम् स्पष्टं। तत्त्वज्ञानम् एतत् बहु अवश्यं ज्ञातव्यं, यतोहि अन्यथा भगवता विषये विचारम् अनुचितं भवति। अतएव नैके प्रश्नाः सम्भवन्ति, परन्तु अहं यद् वक्तव्यं तदेव मया अद्य उक्तं भवति। नैके जनाः एवमपि प्रश्नं कुर्वन्ति, अयं तु गोपः, गोपालकः, सः क्षत्रियः न। यदि क्षत्रियः स्यात् तर्हि राजानो बहुवल्लभाः इत्युक्त्यनुसारेण ताः स्त्रियः परिणमेत्। सः क्षत्रियः न, तथापि कथं सः तादृशाः स्त्रियः कथं परिणमति इति केचन वदन्ति, आक्षेपमपि कुर्वन्ति। परन्तु सः वस्तुतः वसुदेवस्य पुत्रः खलु। तदनन्तरं नन्दगोपस्य समीपे आगत्य गोपवत्, गोपालवत्, गोपालकवत् सः जीवनं कृतवान्। परन्तु वस्तुतः सः क्षत्रियः एव। क्षत्रियाणां नियममस्ति, राजानो बहुवल्लभाः। क्षत्रियराजानः ते यावत् ते इच्छां कुर्वन्ति तावत्पर्यन्तं ते विवाहं कर्तुं शक्यते एव। राज्ञां सकाशे कियन्त्यः स्त्रियः सन्ति तावत् तेषां भूषणमेव। राज्ञाम् अयं कश्चन नियमः अस्ति। अत एव राजा दशरथः बहून् विवाहान् सः कृतवान्। तद् दोषाय न भवति। तथापि आक्षेपकाराः एवम् आक्षेपं कुर्वन्ति, सः भगवान् खलु, सः कथं तादृशाः स्त्रियः कथं विवाहं सः कुर्यात् इति एवमेव आक्षेपं कुर्वन्ति। तत्रापि अयमेव उत्तरम्, इदमेव उत्तरं। तस्य स्वभोगार्थं सः न विवाहं कृतवान्। अपि च अत्र धर्मसूक्ष्मविचारः अपि कश्चन अस्ति। याः स्त्रियः सः कृष्णः परिणतवान् तासु सर्वासु अपि लक्ष्म्याः आवेशः अस्ति, लक्ष्म्याः सन्निधानम् अस्ति। तत्र विवाहं कृत्वानन्तरमपि सः तासु विद्यमानायाः लक्ष्म्याः सकाशात् एव सः जीवनं कृतवान्, न तु ताभिः स्त्रीभिः साकम् इत्यपि आचार्यमध्वाः
भागवत तात्पर्यनिर्णये वदन्ति। यथा पञ्चपाण्डवाः सन्ति खलु, एकस्याम् एव द्रौपद्यां पञ्चकन्याः आसन्। धर्मराजस्य पत्नी, वायुदेवस्य पत्नी, इन्द्रस्य पत्नी, एवं अश्विनी देवतानां पत्नी। पञ्चकन्यानां समावेशानन्तरं तां द्रौपदीं पञ्च पाण्डवाः विवाहं कृतवन्तः। एवमेव अत्रापि सर्वासु स्त्रीषु लक्ष्म्याः आवेशः आसीत्। सः श्रीकृष्णः अपि तया सह एव सः जीवनं कृतवान्, भोगादिकं कृतवान् इति तात्पर्यतः अस्माभिः विज्ञायते। अतः भोगासक्तः न, नित्यतृप्तः एव। अवगतं वा? आम्, बहु सुन्दरं, बहु Thanks a गम्भीरः। lot. So many interesting news. भवतु अस्य श्लोकस्य तावत् विशेषार्थः भवति, परन्तु अहं तत्र लेशतः एव अहं वदामि। पूर्ण अनन्य सुखोद्भासि, अस्मिन् पदे एव गाढः अर्थः अस्ति। पूर्ण अनन्य सुखोद्भासि। सुखोद्भासि इति शब्दस्य अर्थः कः? सुख प्रापकः। सुख उद्भासि नाम सुखोत्पादकः, सुख प्रापकः इति अर्थः। अत्र सुख प्रापकः इति सुख शब्दस्य विशेषणद्वयमस्ति। पूर्ण अनन्य, पूर्णं सुखं उत्पादयति, अपि च अनन्य सुखं उत्पादयति। एवं खलु? पूर्ण अनन्य सुखोद्भासि इत्यर्थः। सुखोद्भासि इति शब्दस्य सुखोत्पादकः इति अर्थः। तत्र सुख शब्दस्य विशेषणद्वयम् अस्ति, पूर्ण अनन्य इति। पूर्णं यत् सुखं भवति तस्य उत्पादकः इति एकः अर्थः। अनन्यं यत् सुखं भवति तादृशस्य सुखस्य उत्पादकः इत्यपि अर्थात् पूर्ण सुखं नाम किम्? जानन्ति वा पूर्णं सुखम् इति चेत्? भगवान् तस्य आधारं, सुखस्य, पूर्णसुखस्य आधारः। अत्रापि सूक्ष्मविचाराः सन्ति। ये जीवाः सन्ति, जीवस्य स्वरूपभूतसुखम् इति कश्चन विद्यते। स्वरूपभूतसुखम् यथा एकं बाटिल् अस्ति, तस्य सामर्थ्यं किम् इति चेत् केवलं 1 लीटर् एव तस्य सामर्थ्यम्। अपरम् अन्यत् अपि बाटिल् अस्ति, तस्य सामर्थ्यं किम् इति चेत् 2 लीटर्स्। एकस्मिन् बाटिल् मध्ये पूर्णं भवति इति चेत् 1 लीटर् जलं पूर्णम् अस्ति इति अस्माभिः चिन्त्यते। अन्यस्मिन् बाटिल् मध्ये अपि पूर्णं जलम् अस्ति इति चेत् तत्र लीटर् द्वयम् अस्ति इति अस्माभिः चिन्त्यते। परन्तु उभयत्रापि पूर्णमेव, परन्तु परिमितिः परिमितिः भिन्ना एव। अत्र 1 लीटर्, अपरत्र 2 लीटर्स् इति। एवं खलु? तद्वत् अत्रापि मयि पूर्णसुखं विद्यते इति चेत् मम योग्यतानुसारेण यत् पूर्णं सुखं
स्यात् तत् मम पूर्णसुखम्। अपि च भवत्सु पूर्णसुखम् इति चेत् भवतां योग्यता या वर्तते तादृशयोग्यतानुसारेण यत् पूर्णं सुखं भवति तद् भवतां पूर्णसुखम्। एतत् अवगतं वा? स्पष्टं वा? मम पूर्णसुखं नाम मम योग्यतानुसृत पूर्णसुखम्। भवतां पूर्णसुखं नाम भवद्योग्यतानुसारं यत् सुखं वर्तते तत् भवतां पूर्णसुखम्। एवं तर्हि सर्वेषामपि जीवानां यत् स्वरूपभूतं सुखं वर्तते तस्य तादृशस्य सुखस्य पूर्णतया प्रापयति सः भगवान्। यदि बालः अस्ति तस्य परिमितिः काचन वर्तते, तस्य सुखस्य प्रापकः भगवान् एव, परन्तु तत् सुखं तु पूर्णतया तस्य भविष्यति। एवमेव ज्येष्ठानां योग्यता भिन्ना वर्तते, मुनीनां योग्यता भिन्ना वर्तते, देवानां योग्यता भिन्ना वर्तते, तमोयोग्यानां जीवानामपि योग्यता भिन्ना वर्तते। अत्र व्यत्यासः भविष्यत्येव। केचन तमोयोग्याः, केचन नित्यसंसारिणः, केचन मोक्षयोग्याः, केचन अन्धन्तमोयोग्याः। इत्येवं रीत्या सर्वेषामपि योग्यता भिन्ना वर्तते। तादृश योग्यतानुसारेण स्वस्व पूर्णसुखं यद् भवति तस्य सुखस्य प्रापकः भगवान्। अवगतम्। अपि च अनन्यसुखं नाम किम्? अनन्यसुखम् इति पदस्य अर्थः वयम् अधुना अस्माकं जीवने वयं स्मः खलु। संसारे सम्प्रत्यपि वयं संसारे स्मः, परन्तु अस्माकं स्वरूपभूतसुखस्य अनुभवः संसारे न जायते। अस्माकं स्वरूपभूतसुखस्य पूर्णतरेण अनुभवः संसारे न जायते। यदा वयं मोक्षे गच्छामः अथवा मोक्षं प्राप्नुमः तत्रैव तादृशस्य सुखस्य पूर्णतरेण अथवा पूर्णतरया अनुभवः जायते। तत्सुखं तु अनन्या एतावत्पर्यन्तम् अनुभूतं वा नानुभूतं। तस्य अनुभवः मोक्षे एव जायते। तथा च मोक्षपर्यन्तं तादृशसुखस्य अनुभूतिर्न जायते, मोक्षे एव जायते इति कृत्वा अनन्यसुख उत्पादकः, असदृशसुखोत्पादकः। अनन्यशब्दस्य अर्थः कः? असदृशः इत्यर्थः। असदृशः इत्यर्थः अर्थात् संसारे अस्माभिः नानुभूतः अननुभूतसुखस्य उत्पादकः इति यावत्। अद्वितीय अपि अद्वितीयं सुखम्। आम् सत्यम्। अलं वा? आम् आम् यथा भवान् इच्छति। अलं यतोहि विषयाः अतिसूक्ष्मगर्भिताः, अतः एकवारं चिन्तनं कुर्वन्तु, तत्रैव सम्यक् अवगच्छामः। नो चेत् यद् मया उक्तं तद् भवद्भिः विस्म्रियते। Я что-то перегрелась.
एकवारं चिन्तनं कुर्वन्तु तदैव स्पष्टीभविष्यन्ति। अहं ध्वनिमुद्रणं करोमि, अत एव पुनः श्रवणं करिष्यावः सर्वे श्रोतृभ्यः। ते विषयाः विस्मृताः भविष्यन्ति। आम्, नूनं विषयः बहु गम्भीरा सूक्ष्मा अपि तदेव। एते विषयाः उद्ग्रन्थेषु वर्तन्ते, परन्तु अत्रापि ते एव विषयाः आचार्यमध्वाः मनसि निधाय सूक्ष्मतरेण अत्र ते उल्लेखं कृतवन्तः। धन्यवादः। अपि च एकः तत्र अस्ति विचारः मम, अस्माकं सिद्धान्त विचारधारे किञ्चित् भिन्नता अपि वर्तते, अत एव केचन भवद्भिः प्रतिपादिताः भागः प्रथमतः स्पष्टं न अवगताः, अत एव किञ्चित् चिन्तनं कृत्वा यदि तादृशाः विषयाः सन्ति चेत् भवन्तः अपि मां सूचयन्तु, अहमपि ज्ञातुम् इच्छामि। अस्तु। अस्तु, हरे कृष्ण, नमो नमः, बहु धन्यवादः। पुनः मिलामः। ధన్యవాదాలు.